नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौताग्रः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। योगेन चित्तस्य पतेन वाचां मलं शरीरस्य च वैद्यकेन गोपाकरोत्तं प्रपरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। वृत्तो भाष्ये तथा नाम धातुपारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसङ्ग्रहः। अस्तु, गतकक्षायाम् अस्माभिः किं किं चर्चितं ऋलृक् इति सूत्रमधिकृत्य तावत् चर्चा प्रवृत्ता। लृवर्णस्य सूत्रे उपयोगः अस्ति वा नास्ति वा, अस्य शास्त्रे लृवर्णस्य शास्त्रे कुत्र कुत्र प्रयोजनमस्ति इत्यादि विषयम् अधिकृत्य तत्र चर्चा कृता। अन्ते यदृच्छाशब्दानाम् अथवा अशक्तया शक्तिवैकल्यात् प्रयुक्तानां शब्दानां यदा अनुकरणं क्रियते तस्य लोके साधुत्वम् अस्ति वा नास्ति वा, तादृशेषु लृकारेषु किं शास्त्रं प्रवर्तनीयं वा न वा इत्यादि विषयं सर्वं तत्र आदौ चर्चितं ऋलृक् सूत्रे। इदानीं तृतीयं सूत्रम् एओङ् इति। एओङ् इति सूत्रं पश्यामः। एकं निमिषम्। एओङ् इति तृतीयं सूत्रम्। अत्र किमुच्यते, वृत्तो किमुक्तमस्ति, ए ओ इत्येतौ वर्णौ उपदिश्य अन्ते ङकारम् इतं करोति प्रत्याहारार्थं तस्य ग्रहणं भवति एकेन एङि पररूपम् इति एकारेण। अतः एओङ् इति सूत्रे द्वौ वर्णौ उपदिश्य एकार ओकारो उपदिश्य ङ इति अनुबन्धं शास्ति सूत्रकारः। ङकारम् अनुबन्धं करोति। किमर्थं? प्रत्याहारः यथा स्यात् प्रत्याहारार्थम्। कति प्रत्याहाराः अत्र भवन्ति इति चेत् अत्र एङ् इति एकः एव। एङ् इति एकस्य प्रत्याहारस्य कृते एओङ् इति सूत्रं रचितं। ननु पूर्वेषां पूर्वोक्तानां वर्णानाम् अत्र ङकारेण प्रत्याहारः भवति वा? पूर्वोक्तवर्णे पूर्वोक्ताः वर्णाः ये सन्ति तैः सह ङकारस्य प्रत्याहारः भवति वा? अङ् इङ् उङ् इति एवम् इति चेत् एवं नास्ति। अतः अत्र वृत्तौ किमुक्तम्, इत्येतौ वर्णौ उपदिश्य पूर्वांश्च अन्ते इति अनुक्त्वा केवलम् अन्ते ङकारम् इतं करोति इति वदति। पूर्वेषु पूर्वोक्त सूत्रद्वये तावत् अयं ऋलृक् इत्यत्र ङकारमितं ऋलृक् इति ककारमितं करोति, पूर्वांश्च अन्ते ककारमितं करोति इति उक्तम् आसीत् पूर्वम्। अत्र पूर्वोक्तवर्णैः सह अत्र ङकारस्य प्रत्याहारः नैव शक्यते। अतः कुत्रापि तस्य प्रयोजनं नास्ति इति कृत्वा अन्ते ङकारम् इतं करोति। एङ् इति एकप्रत्याहार लाभाय। एवञ्च एओङ् इति सूत्रे वर्णौ उपदिश्य एओ इति एतेतो वर्णौ उपदिश्य अन्ते ङकारम् इतं करोति प्रत्याहारार्थं तस्य ग्रहणं भवति एकेन एङि पररूपम् अदेङ्गुणः इत्यादिषु च एङ् इत्यत्र ङकारस्य ग्रहणं यथा स्यात्, ङकारेण प्रत्याहारः यथा स्यात्, अतः एकार ओकारो गृह्यते। अवगतं वा? अवगतं महोदय। एकः एव प्रत्याहारः। एकार ओकारो यत्र अभीप्सितौ भवतः वर्णौ तत्र एङ् इति प्रत्याहारं शास्ति। एङि पररूपम् अदेङ्गुणः इत्यादिषु। तदनन्तरं द्वितीयं चतुर्थं सूत्रम् ऐ औच् इति। ऐ औ इति एतौ वर्णौ उपदिश्य एकं निमिषम्। ऐ औ इति एतौ वर्णौ उपदिश्य पूर्वांश्च अन्ते
प्रत्याहारार्थम् ऐ औ इति चकारम् इतं करोति प्रत्याहारार्थं तस्य ग्रहणं भवति चतुर्भिः। ऐ औच् इति सूत्रे ऐकार औकारम् उपदिश्य च इति वर्णस्य इत्संज्ञा क्रियते। एतेन चकारस्य उपयोगेन कति प्रत्याहाराः सम्पद्यन्ते इति चेत् चत्वारः। अचः परस्मिन् पूर्वविधौ इति अच् इत्यत्र अकारेण, इच एकाचों प्रत्ययवच्च इति सूत्रे इच् इति प्रकारेण, एचो जबायावः इत्यत्र एकारादारभ्य ए ओ ऐ औच् इति एकारेण एच् इति प्रत्याहारः। एवमेव वृद्धिरादैच् इत्यत्र ऐकारेण च ऐ औ इति एवं चत्वारः प्रत्याहाराः अत्र चकारेण सम्पद्यन्ते। एवं च ए ओङ् ऐ औच् इति एतत् सूत्रद्वयं यदस्ति तत्र एकमपि सूत्रं कर्तुं शक्यते स्म। नाम एकेनैव सूत्रेण ए ओ ऐ औच् इति कृते अपि एच् प्रत्याहारः सिद्ध्यति, परन्तु एङ् प्रत्याहारः नैव शक्यते। अत्र भवन्तः पश्यन्तु किं कृतम्। एकार ऐकारो ओकार औकारो च तुल्यजातीयो वर्णौ खलु। ए ऐ ओ औ इति एतौ वर्णौ तावत् तुल्यजातीयौ स्तः, परन्तु यत्र यत्र एकारग्रहणं भवति तत्र तत्र ऐकारस्य ग्रहणम् इष्टं नास्ति। यत्र यत्र च ऐकारस्य ग्रहणम् इष्यते तत्र तत्र एकारस्य ग्रहणं नेष्यते। एवमेव ओकारविषयेपि औकारविषये च। अतः पृथक् सूत्रं करोति सूत्रकारः। ए ओङ् ऐ औच् इति पृथक् करोति। किमर्थम् इति चेत् सवर्णग्रहणेनापि ग्रहणं भवति वा? कुतः? एकारस्य यत् स्थानमस्ति तदेव च ऐकारस्यापि स्थानं, कण्ठतालु। एकारस्य यः प्रयत्नः स एव प्रयत्नः ऐकारस्य च। एवं च तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रेणापि एकारेणैव ऐकारस्यापि ग्रहणम्, ओकारेण औकारस्य च ग्रहणं भवितुं शक्यते स्म। पुनः सूत्रकरणं ज्ञापयति यत् एकारेण ऐकारस्य ग्रहणम्, ऐकारेण च एकारस्य ग्रहणम्, एवमेव ओकारेण औकारस्य औकारेण च ओकारस्य च इति एवं सावर्ण्यम् इष्टं नास्ति इति। अतः पृथक् पृथक् करोति सूत्रम्। अवगतं वा? आं महोदय। आं महोदय। एवं च यद्यपि तुल्यस्थानिनौ तुल्यप्रयत्नवन्तौ च एतौ एकार ऐकारो ओकार औकारो च, तथापि एतेषां सावर्ण्यम् इष्टं नास्ति। अन्यत्र यथा अकारः सवर्णान् आकारादीन् गृह्णाति, एवं एकारः ऐकारं न गृह्णाति, एवमेव ऐकारः एकारं न गृह्णाति, ओकारः औकारम् औकारश्च ओकारं न गृह्णाति इति एवं कृत्वा तत्र व्यत्यासः कृतः अस्ति। अतः पृथक् पृथक् सूत्रं कृतम्। ए ओङ् इति एकं सूत्रम्, ऐ औच् इति एकं सूत्रम्। अवगतं वा? इदानीं महोदय अत्र ऐ औ इत्येतौ वर्णौ उपदिश्य पूर्वश्च अन्ते चकारमितं पूर्वश्च अन्ते किमर्थं पूर्वः? किमर्थम् इति चेत् अयं चकारः अस्य कृते एव इति न, ऐच् इति प्रत्याहारनिर्माणं कर्तुम् एव चकारस्य उपयोगः भवति इति न। पूर्वेषामपि वर्णानाम् अन्तिमो वर्णः इदम्। अयं वर्णः अन्तिमः केषां कृते? ऐ औच् इति सूत्रस्य कृते एव न, अपि तु पूर्वोपदिष्टानामपि वर्णानां कृते अयं चकारः अन्तिमः इति। अतः अच्चित्यपि प्रत्याहारः, अच्चित्यपि प्रत्याहारः, इच्चिति प्रत्याहारः,
एचिति ऐचिति इति एवं कृत्वा प्रत्याहारः सिद्ध्यन्ति। प्रत्याहारः कथं भवति? आदिः अन्त्येन सहेता इति सूत्रं खलु। हा आदिवर्णः अन्त्येन इतासः इति उच्यते। अन्तिमः कस्य कृते अन्त्यः? अन्तिमवर्णः कस्य कृते इति अपेक्षा भवति। अन्तिमवर्णः सः भवति यस्मात् पूर्वं कश्चित् विद्यते, परं किमपि न विद्यते, स आदिमः अथवा स अन्तिमः। तो यदि अन्तिमः चेत् कस्य कृते अन्तिमः इति वक्तव्यम्। अतः अत्र पूर्वेषां वर्णानामपि कृते अस्य सूत्रस्य ये वर्णाः सन्ति, अस्मिन् सूत्रे ये वर्णाः सन्ति तेषां कृते अपि ए ओङ् सूत्रे तावत् तथा नास्ति। ए ओङ् सूत्रे पश्यन्तु, अयं ङकारः पूर्वेषां वर्णानां कृते अन्तिमः नास्ति। इत्युक्ते अङ् इति प्रत्याहारः नैव भवति, इङ् इति प्रत्याहारः नैव भवति, उङ् इति वा ऋङ् इति वा लृङ् इति वा किमपि न भवति। एङ् इत्येव भवति, एक एव प्रत्याहारः। अतः अयं ङकारम् इतं करोति, अन्ते ङकारम् इतं करोति, उपदिश्य अन्ते। अत्र कथमुक्तं? चकारस्य केवल अत्रैव सूत्रे उपयोगः अस्ति इति न, पूर्वेषां वर्णानां कृते अपि अयम् उपयुज्यते। अयम् अन्तिमः। पूर्वोक्ताः ये वर्णाः सन्ति तदपेक्षया अपि अयं चकारः अन्तिमो वर्णः। अवगतं वा? अवगतं महोदय, धन्यवादः। इदानीं प्रश्नः उत्पद्यते। सावर्ण्यम् इष्टं नास्ति, सावर्ण्यम् इष्टं नास्ति यथा वयं वदामः, तर्हि किमपि उदाहरणम् अस्ति वा? इत्युक्ते तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रं वर्तते। तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रस्य को अर्थः? येषां वर्णानां स्थानम् अभ्यन्तरं स्थानं समानं भवति, तर्हि तौ वर्णौ मिथः सवर्णौ भवतः इत्युक्तम्। इदानीम् एकारस्य ऐकारस्य च स्थानं किमस्ति? एदैतोः कण्ठतालु इत्युक्तम्। कण्ठतालु। अनयोः कः प्रयत्नः? विवृतम् ऊष्मणां स्वराणां च इत्युक्तत्वात् विवृतप्रयत्नवन्तौ। अतः ए ऐ इति एतयोः वर्णयोः स्थानमपि समानं, प्रयत्नोऽपि तुल्यः। स्थानप्रयत्न समानवताम् एते समानवतोः एतयोः सावर्ण्येन एव ग्रहणं सिद्ध्यति खलु। यथा अकारस्य विषये आकारस्य निर्देशः नैव क्रियते। अयवण् इति सूत्रे केवलः अकारः उच्यते, निर्दिश्यते। तेषां सवर्णानाम् आ इति दीर्घप्लुतानां तेषामपि निर्देशः क्रियते वा सूत्रकारेण? नैव क्रियते। तर्हि तेषां ग्रहणं कथं भवति? सवर्णसंज्ञा अस्ति इति कृत्वा सावर्ण्येन तेषां सिद्धिः भवति, ग्रहणसिद्धिर्भवति। एवमेव अत्रापि कर्तुं शक्यते खलु इति प्रश्नः। एतयोरपि एकारयोरपि स्थानं समानं, प्रयत्नोऽपि समानः। यदि स्थानप्रयत्नौ समानौ एतयोः वर्णयोः, तर्हि सावर्ण्येनैव ग्रहणं भवतु। एङ् इति प्रत्याहारं कुर्वन्तु, ऐच् इति प्रत्याहारः मास्त्येव इति। तर्हि उच्यते तथा नास्ति, ऐच् इति प्रत्याहारः पृथक् करणीयः। एङ् इति प्रत्याहारे कृते क्वचित् केवलस्य ऐकार औकारयोरेव ग्रहणम् इष्टं भवति क्वचित्। उदाहरणार्थं वृद्धिरादैच्, वृद्धिरादैच् इति सूत्रमस्ति। वृद्धिरादैच् इति सूत्रे कस्य अथवा केषां वर्णानां वृद्धिः इति संज्ञा क्रियते? आ ऐ औ इति सूत्राणाम्, आ ऐ इति वर्णानां खलु। आ ऐ औ इति वर्णानां वृद्धिः इति संज्ञा क्रियते। यदि सवर्णग्रहणेन ग्रहणं भवति इति कारणेन केवलं एङ् इति प्रत्याहारः क्रियते, न तु ऐच् इति प्रत्याहारः। अथवा एङ् इति सूत्रमस्ति, ऐच् इति सूत्रं नास्ति। तर्हि ऐकार औकारो कथं गृह्येते इति चेत् सवर्णग्रहणेन गृह्येते। एकारः स्वसवर्णम् ऐकारमपि गृह्णाति, ओकारः स्वसवर्णम्
औकारमपि औ। गृह्णाति इति न्यायेन यत्र यत्र एकारः वर्तते तत्र तत्र ऐकारोऽपि वर्तते। यथा तत्र अकारग्रहणेन आकारादीनां ग्रहणं भवति एवम् एकारः ऐकारं गृह्णाति, ओकारः औकारं गृह्णाति इति सावर्ण्येनापि इष्टं सिद्ध्यति इति कश्चित् पृच्छेत। तं वदति तथा नास्ति, तथा न इष्टं नास्ति। क्वचित् केवलस्य ऐकारस्य ग्रहणम् इष्टम् अस्ति, क्वचित् औकारस्य एव ग्रहणम् इष्टमस्ति। तत्र प्रत्याहारेण निर्देशः करणीयः वर्तते। अतः सूत्रकारः किं करोति, पृथक् पृथक् सूत्रं करोति। अवगतं वा? केवलं ए ऐ औ औ मध्ये एवम् अस्ति, अन्यथा नास्ति। अन्यत्र नास्ति। अकारः आकारान् गृह्णात्येव। तत्र गृह्णातु इति कृत्वा प्रयत्नभेदे अपि तस्य आरोपितं प्रयत्नवैषम्यं कृतं सूत्रकारेण। अकारः संवृतप्रयत्नवान् अकारः, आकारादयस्तु विवृतप्रयत्नवन्तः। एवं प्रयत्नभेदे अपि साम्यं यथा भवतु, सवर्णग्रहणेन एतेषां ग्रहणं यथा सिद्ध्यतु इति न कृत्वा किं कृतं सूत्रकारेण, अकारः अत्र विवृतः इत्युक्तम्। प्रयत्नभेदे सत्यपि सवर्णग्रहणेन ग्रहणं यथा स्यादिति कृत्वा आरोपितं सावर्ण्यम् उक्तम् अथवा आरोपितं प्रयत्नभेदम् उक्तम् अकारविषये। अत्र सावर्ण्यं स्वतःसिद्धम्, एकार ऐकारयोः ओकार ऐकारयोः यत् स्वाभाविकम् एतेषां सावर्ण्यम् अस्ति, तथापि एतत् मास्तु पृथगेव तिष्ठतु इति कृत्वा प्रयोजनम् उद्दिश्य एवम् उक्तम्। अवगतं वा? अवगतं, धन्यवादः। इदानीं तम् ऐ उण् ऋलृक् ए ओङ् ऐ औच् इति सूत्राणि उक्त्वा तत्र अच्चिति प्रत्याहारः स्वरविषये, नाम स्वराणां विषये कृत्स्नम् उक्तम्। इदानीम् इतः परं यत् व्यञ्जनानां विषये भवति चर्चा। इदानीं पृच्छते अयं विषयः वर्तते यत्र प्रत्याहारे अनुबन्धानां स्थानं किम् इति। प्रत्याहारः वर्तते खलु, प्रत्याहारः इत्युक्ते अच् इति प्रत्याहारः, अक् इति प्रत्याहारः, इक् इति प्रत्याहारः, एवं प्रत्याहाराः सन्ति। तत्र ये वर्णाः उक्ताः सन्ति तेषां मध्यपतितानाम् अकारादारभ्य चकारपर्यन्तम् अच् इति प्रत्याहारः, इकारादारभ्य चकारपर्यन्तम् इच् इति प्रत्याहारः। एवं प्रत्याहारविषये ये मध्ये वर्णाः उक्ताः सन्ति तेषां ग्रहणं भवतु इति कृत्वा प्रत्याहारनिर्माणं कृतम्। परन्तु अत्र यथा वर्णाः उपदिश्यन्ते तथैव इत्संज्ञकाः अपि उपदिश्यन्ते। अत्र ऐ उण् इत्यत्र नकारः, ऋलृक् इत्यत्र ककारः, ए ओङ् इत्यत्र ङकारः, ऐ औच् इति चकारः। इदानीम् अच् इति प्रत्याहारे अनुबन्धकाः अपि आगताः, अनुबन्धकाः वर्णाः अपि आगताः, एवमेव अन्येपि वर्णाः आगताः सन्ति। यथा अकारः अच् इति प्रत्याहारेण गृह्यते एवं नकारोऽपि गृह्यते वा न वा? अण् इति प्रत्याहारे नकारस्य स्थानम् अस्ति वा न वा? अण् इति अथवा अच् इति प्रत्याहारे ऋकारस्य यथा ग्रहणं भवति तथा ककारस्यापि ग्रहणं भवति वा न वा इति प्रश्नः क्रियते। इदानीम् अनुबन्धानां किं स्थानं, प्रत्याहारे अनुबन्धानां स्थानम् अस्ति वा न वा इति विषये चर्चा क्रियते। अवगतं वा? पृष्टुराशयः? प्रत्याहारे अकारादारभ्य चकारपर्यन्तानां वर्णानां सङ्ग्रहः विद्यते। तत्र ण क ण क ङ च इति एतेषाम् अपि वर्णानाम् अच् प्रत्याहारे ग्रहणं कुतो न भवति? दृष्टं किम्? यत्र यत्र अच् इति प्रत्याहारः भवति तत्र वयं सर्वे ऐ उ ऋलृ ए ओ ऐ औ इति एतेषां स्वराणामेव ग्रहणं कुर्मः। ऐ उण् इति नकारः यद्यपि वर्तते परन्तु नकारस्य कुत्रापि तत्र चर्चा न क्रियते। नकारे परे अच्कार्यं कुत्रापि नास्ति, ककारे च परे अच्कार्यं कुत्रापि नास्ति। एवं कुतः नास्ति इति दृश्यते, कुतः नास्ति इति वक्तव्यं खलु।
अतः प्रत्याहारे अनुबन्धानां किं स्थानं भवद्भिः किम् उच्यते आदिः अन्त्येन इता सह मध्यपतितानां सर्वेषां ग्रहणं भवति इति अच्युति संज्ञा भवति इत्युक्तम् आदिवर्णः अन्त्येन इता सह स्वस्य मध्यपतितानां च किं भवति अच्युति संज्ञा भवति अक्किति संज्ञा भवति इत्येवं कृतं सूत्रकारेण यद्येवं तर्हि नकारस्य अच् संज्ञा कुतो नास्ति ककारस्य इत् संज्ञा कुतो नास्ति अनुबन्धानाम् अच् संज्ञा किमर्थं नास्ति एवं व्यञ्जनविषये अपि यदि हल् इति संज्ञा भवति तर्हि तन्मध्यपतितानां व्यञ्जनानामपि ग्रहणं कुतो नास्ति नाम अनुबन्धसंज्ञकानां कुतो नास्ति इति आशयः अतः उच्यते काशिकायाम् उच्यते प्रत्याहारेऽनुबन्धानां कथमज्ग्रहणेषु न आचारादप्रधानत्वात् लोपश्च बलवत्तरः प्रत्याहारे अनुबन्धानां कथम् अज्ग्रहणेषु न अज्ग्रहणेषु शास्त्रेषु अच् यत्र ग्रहणम् अच् इति शब्दस्य ग्रहणं यत्र विद्यते गृह्यते यत्र इति ग्रहणं यस्मिन् शास्त्रे अच् इति ग्रहणं भवति तेषु अनुबन्धानां कुतो ग्रहणं न प्रत्याहारे अनुबन्धानां कथम् अज्ग्रहणेषु न ग्रहणम् इति प्रश्नः आदिमा पंक्ति या अस्ति तत्र प्रश्नः वर्तते प्रत्याहारे अनुबन्धानां कथम् अज्ग्रहणेषु न तस्य समाधानम् उच्यते आचारात् अप्रधानत्वात् लोपश्च बलवत्तरः एतत् अत्र कारणत्रयं विद्यते एकः तावत् आचारः इत्युक्ते सूत्रकारस्य आचरणं व्यवहारः सूत्रकारस्य व्यवहारात् न ग्रहणम् अन्यत् कारणम् अप्रधानत्वात् प्राधान्यं नास्ति अतः अनुबन्धानां ग्रहणं न भवति तृतीयं कारणं लोपश्च बलवत्तरः लोपः भवति तेषाम् अनुबन्धानाम् अतः ग्रहणं न भवति एकैकशः पश्यामः स्क्रीन् न दृश्यते न दृश्यते वा दृश्यते खलु दृश्यते महोदय दृश्यते वा स्क्रीन् दृश्यते एवञ्च प्रथमं कारणम् उच्यते आचारात् भवद्भिः यदि कौमुदी पठिता चेत् अनुनासिकः इत्यादि निर्देशात् इत्युक्तमस्ति इत्संज्ञकानां ग्रहणं नास्ति कुतः अनुनासिकः इत्यादि निर्देशात् इति वाक्यं कौमुदी मध्ये वर्तते तदेव इत्यादि निर्देशः इत्युक्ते आचारस्य व्यवहारः सूत्रकारस्य व्यवहारः ज्ञापयति यत् प्रत्याहारसूत्रेषु प्रत्याहारे तावत् अनुबन्धानां ग्रहणं नास्ति अच् इति प्रत्याहारे नकार ककार ङकारादीनां ग्रहणं नास्ति इति आचारस्य व्यवहारः ज्ञापयति कथं कृत्वा इति पश्यामः प्रत्याहारे अनुबन्धानाम् अग्रहणे प्रथमहेतुः तावत् आचारात् इति आचरणम् आचारः घञ् प्रत्ययः भावे भवति आचार्यस्य व्यवहारः आचार्यस्य प्रवृत्तिः इति उदाहरणम् उक्तम् उणादयो बहुलं त्रिषि मृषि कृषेः काश्यपस्य अनुनासिकः इत्यादि निर्देशः इति उणादयो बहुलम् इति सूत्रं पश्यामः उणादयो बहुलम् इति सूत्रमस्ति कुत्र अस्ति इदं सूत्रं तृतीयाध्यायस्य तृतीयपादस्य आदिमं सूत्रम् उणादयो बहुलं भूतेऽपि दृश्यन्ते भविष्यति गम्यादयः एवं कृत्वा तत्र वर्तते उणादयो बहुलम् इति सूत्रं पश्यन्तु तत्र उणादयो इति शब्दस्य निर्देशः कृतः उणादयः इति अयं निर्देशः नैव साधुः इति कुतः अयम् उकारः कीदृशः वर्णः इग् वर्णः उकारः अस्ति वा इक् प्रत्याहारे उकारस्य स्थानमस्ति वा न वा अस्ति नकारः अच् प्रत्याहारे मध्ये भवति वा न वा अयि उण् इत्यत्र नकारः वर्तते नकारस्य इदानीम् अत्संज्ञा अस्ति इति चेत् पक्षः तर्हि नकारस्य अत्संज्ञायां सत्यां किं भवति अयं नकारः अज् वर्णः उकारश्च इग् वर्णः इकः यण् अचि
इको यणचि इति तत्र सूत्रस्य प्रवृत्तिर्भवति। उकारस्य किं भवति? वकारादेशः भवति। उणादयः इति शब्दं वक्तुं शक्यते वा सूत्रकारेण? तर्हि वृणादयः बहुलम् इति वक्तव्यं स्यात्। वृणादयो बहुलम् इति वक्तव्यं स्यात्। किं करोति? उणादयो बहुलम् इति वदति। अरे एकस्मिन् पदे संहिता नित्या अस्ति। संहितेकपदे नित्या इत्युक्तम्। एकस्मिन्नेव पदे नित्यं भवति संहिता। संहिताकार्यं पाक्षिकम् इति कश्चित् वदेत्, तर्हि उच्यते एकस्मिन् पदे तु सा नित्या भवति। उणादयः इति एकं पदं खलु? एकस्मिन् पदे तावत् नित्या यदि संहिता भवति तर्हि उकारस्य इग्वर्णत्वात् नकारस्य च अज्संज्ञकत्वात् किं भवति? अचिपरे इकः स्थाने यणादेशो भवति इति कृत्वा उकारस्य वकारादेशः स्यात्। तर्हि निर्देशः कीदृशः स्यात्? उणादयो बहुलम् इति अकृत्वा वृणादयो बहुलम् इति वक्तव्यं स्यात्। परन्तु सूत्रकारः तथा न करोति। उणादयो बहुलम् इति उकारस्य स्थाने वकारम् अकृत्वा निर्दिशति। अयं सूत्रकारस्य आचारः, व्यवहारः ज्ञापयति। किमिति? नकारस्य अनुबन्धकस्य नकारस्य अच् इति प्रत्याहारे ग्रहणं नास्ति। नकारस्य अच् संज्ञा नास्ति। अतः अत्र यणादेशः नैव कृतः इत्येकम्। त्रिशिं ऋषि कृषेः काश्यपस्य इति सूत्रं वर्तते। कुत्र अस्ति इदं सूत्रं? प्रथमाध्यायस्य द्वितीये पादे वर्तते। त्रिशिं ऋषि कृषेः काश्यपस्य प्रलो विपधात् धलादेः संश्च उकालो झ्रस्वदीर्घप्लुतः इति कृत्वा तत्रापि त्रिशिं ऋषि कृषेः इति मृषि इति इकारस्य अनन्तरं कृषेः इति पदं ककारो वर्तते। मृषि इति इकारः इत्संज्ञकः, ककारः अत्संज्ञकः स्यात्। कुतः? ऋलृक् इति ककारः पठितः। अयं ककारः अत्संज्ञकः यदि भवति तर्हि इकारस्यापि यणादेशः स्यात्। यणादेशे कृते किं रूपं स्यात् सूत्रस्य? त्रिशिमृष्य कृषेः इति स्यात्। त्रिशिमृष्य कृषेः इति। परन्तु त्रिशिं ऋषि कृषेः इत्युक्तम्। इकारस्य स्थाने यणादेशम् अकृत्वा निर्देशं करोति, तद् ज्ञापयति। किमिति? अयं इकारः यणादेशं न लभते। कुतः? अयं ककारः अच् नास्ति इति। अनुबन्धसंज्ञकः ककारः अत्संज्ञकः नास्ति इति। एवमेव अनुनासिकः इत्यादि अत्रापि तथैव अस्ति। अनुनासिकः तत्र ककारे परे इकारस्य यणादेशाभावः ज्ञापयति यत् ककारस्य इत्संज्ञकस्य ककारस्य अनुबन्धकस्य ककारस्य अच् संज्ञा नास्ति इति। अवगतं वा? एतत् सर्वं सूत्रकारस्य आचारः, व्यवहारः। अतः प्रथमः हेतुः सूत्रकारस्य व्यवहारः एव ज्ञापयति। यदि स्वयं सूत्रं कृत्वा स्वयमेव सूत्रे ककारादीन् पठित्वा स्वयमेव तन्निबन्धनम् अज्निबन्धनं कार्यं न करोति तस्मिन् परे इति चेत् तर्हि तत्र सूत्रकारः एव स्वयं तत्र नेच्छति ककारस्य अत्संज्ञाम् अथवा नकारस्य अत्संज्ञां नेष्यति इति एव अर्थः तत्र। अवगतं वा? एक मिनट, वो उणादयो बहुलम का एक बार फिर से बताइए, थोड़ा सूत्र समझ में नहीं आया। सूत्र में उणादयो बहुलम ये सूत्र है, तो उसमें जो उणादि शब्द है ना, उणादि, वो जो उकार है वो इत्संज्ञक है। इक प्रत्याहार में उकार का निर्देश किया है, इक प्रत्याहार में। सो ये उकार जो है वो इक प्रत्याहारांतर्गत है। उसी प्रकार नकार जो है वो अच प्रत्याहारांतर्गत है। आई उन अच प्रत्याहार के अंदर आपको बीच में नकार का निर्देश किया है सूत्रकार ने। तो ये यदि अनुबंधों का भी यदि अच संज्ञा होता, संज्ञा होती, तो नकार के परे रहते इस उकार को यणादेश होना चाहिए था। अच्छा, यणादेश। हाँ, उकार के स्थान में वकार आदेश हो जाना चाहिए था। यणादेश इको यणची से इक के बाद इक जो है, इक क्या है? उकार इक है। अच क्या है? नकार अच है। संज्ञक जो है वो नकार है।
ओके हाँ अगर नकार को अत्संज्ञा होती, नकार का हम्म यदि अत्संज्ञा हम करते, हम्म सूत्रकार को ये अगर अभिप्रेत होता, हाँ तो नकार के परे हाँ उकार के स्थान में वकार आदेश कर देते हो। हाँ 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 सूत्रकार ने ऐसा व्यवहार किया नहीं। अगर कोई ये हम्म कहे कि ये जो संहिता कार्य जो है, हम्म हम जो संधि कार्य करते हैं वो पाक्षिक है, हम्म कोई अगर चाहे तो कर सकता है, कोई चाहे न चाहे तो नहीं भी कर सकता है, ये अगर ये जो कामचार है, चाहे तो करे हम्म चाहे तो ना करे, ये जो है हम्म वो दो दो पदों के बीच में तो हो सकता है, हम्म परंतु एक पद में ये व्यवहार उचित नहीं है। हाँ हाँ एक पद अगर होगा तो वहां संहिता कार्य जो है वो अवश्य करनी चाहिए। हाँ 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 संहिता एक पदे नित्या, एक पद में तो संहिता कार्य नित्य होते हैं, वो उसमें पाक्षिक नहीं है। उसमें प्रयोक्ता का जो है वो इच्छानुरूप वहां पर व्यवहार नहीं होता है। इच्छानुरूप व्यवहार जो है वो पदों के बीच में कर सकता है, दो पदों के बीच में संहिता को वो पाक्षिक कर सकता है, चाहे तो करे चाहे तो ना करे। परंतु एक पद के अंदर वो संहिता को उसको अवश्य करना है। संहिता कार्य जो है ना, संधि कार्य, वो तो अवश्य करना ही करना है उसको। तो इस उस रूप से देखें तो उणादि शब्द जो है वो एक पद है, तो उस पद में तो संहिता विवक्षा के अधीन नहीं है, तो वहां पर नित्य करना चाहिए। उसके बावजूद उन्होंने यहाँ संहिता कार्य की प्राप्ति में भी उन्होंने संहिता कार्य को किया नहीं है। क्यों? क्योंकि आचार्य ये देखते हैं कि नकार जो अनुबंध से इत्संज्ञक जो नकार है वो यहाँ अच ये जो संज्ञा को, ये जो संज्ञा है उसको प्राप्त नहीं होता है नकार। तो नकार को अगर इत्संज्ञा के द्वारा हम इसको निकाल देते हैं और उस नकार को अच ये संज्ञा हम देते नहीं है, तो इस कारण वो अचपरक उकार नहीं है। तो इस कारण उकार को यणादेश किया नहीं है सूत्रकार। ठीक है ओके तो ये सूत्रकार का जो व्यवहार है वो खुद पढ़ते हैं नकार को अच प्रत्याहार के अंदर में, परंतु उस नकार को अच संज्ञा नहीं देते हैं। और वो यहाँ पर वो अज निबंधन कार्य जो है ना, अच संज्ञा निबंधन जो कार्य है उसको करते भी नहीं है। तो ये जो सूत्रकार का व्यवहार है, ये जो आचार है, उनका जो आचरण है, वो हमें ज्ञापित करता है कि सूत्रकार को ये अभिप्रेत नहीं है। तो अनुबंधों का क्या स्थान है, अच प्रत्याहार में स्थान है कि नहीं, तो कहेंगे नहीं है। ये एक हेतु है, एक कारण है, जो आचार प्रत्याहारे अनुबंधानां ग्रहणं नास्ति। कथं किं कारणम् इति चेत् आचारात्। तत्र प्रथमं कारणम् आचारात्। आचारः सूत्रकारस्य आचारः कारणम् अत्र प्रत्याहारेषु अनुबन्धानां स्थानं नास्ति इति। अवगतं वा? अक्षुणकारः अच्त्वेन यदि अग्रहिष्यत् तस्मिन् परे इको यणचि इति उकारस्य यणादेशः अभविष्यत्। तज्ज्ञापयति आचार्यः न भवति प्रत्याहारे अनुबन्धस्य ग्रहः इति। प्रत्याहारे अनुबन्धस्य ग्रहणं नास्ति इति सूत्रकारः ज्ञापयति एवं कृत्वा। तो ये पहला कारण है। अब दूसरे कारण पे जाएंगे। पहला कारण ये बताया आचारात्, दूसरा कारण अप्रधानत्वात्। तो प्रधान नहीं, अयम् अनुबंध संज्ञकाः ये वर्णाः सन्ति ते अप्रधानीभूताः। प्रधानत्वं प्राधान्यं केषां वर्णानाम् अस्ति इति चेत् ये अनित्संज्ञकाः सन्ति, ये इत्संज्ञकाः न सन्ति। अकारः, इकारः, उकारः, ऋ लृ ए ओ ऐ औ इति एते वर्णाः इत्संज्ञकाः न सन्ति। एते प्रधानीभूताः अथवा एते प्रधानवर्णाः। अप्रधानाः वर्णाः के इति चेत् अनुबन्धाः। एतत् कथं ज्ञायते? प्राधान्यम् अप्राधान्यं कथं भवति इति पश्यामः। द्वितीयः हेतुः अप्रधानत्वात् इति। द्वितीयः हेतुः अप्रधानत्वात् इत्युक्तम्। प्राधान्यं च पश्यामः। अणादिभिः संज्ञाभिः वर्णान् प्रत्यायित अनुबन्धान् शास्ति। इदानीम् अण् इत्यादिभिः संज्ञाभिः वर्णानां प्रत्यायनं कर्तुम् इच्छति सः। प्रत्यायनं ज्ञापनं। बालाः अथवा ये प्रयोक्तारः सन्ति ते वर्णान् अणादिभिः संज्ञाभिः प्रयुज्येरन्, नाम तेषां ग्रहणम् एवं कुर्युः एते।
इति कृत्वा किं करोति अकारस्य प्रयोगं कर्तुम् अच् इति प्रत्याहारं शास्ति सः अकारम् अच्त्वेन जानीयात् पुरुषः इति अणादिभिः संज्ञाभिः वर्णान् प्रत्यायीषुः आचार्यः तद्रूपप्रतिपादनाय अणादि रूपप्रतिपादनाय अनुबन्धान् शास्ति अण् प्रत्याहारेण वयं सर्वे अकारं जानीमः खलु उकारं जानीमः इकारं जानीमः अण् प्रत्याहार माध्यमेन अस्माकं बुद्धौ अकारस्य ज्ञानं भवति तदर्थम् अण् प्रत्याहारस्य सिद्धये अनुबन्धं करोति अण् रूपस्यापि ज्ञानं भवेत् खलु यावत्पर्यन्तम् अण् शब्दस्य अर्थः बुद्धौ न भासते तावत्पर्यन्तम् अकारस्यापि ग्रहणं बुद्धौ न भवति अतः आदौ अण् शब्दस्य कः अर्थः इति ज्ञापयितुं सः किं करोति अण् स्वरूपस्य ज्ञापनार्थम् अनुबन्धान् शास्ति नकारं करोति ककारं करोति अक् इति प्रत्याहारश्चेद् वर्तते तर्हि ककारं शास्ति एवं कृत्वा अकारादीन् वर्णान् प्रत्याययितुम् अण् इति संज्ञां करोति अण् इति संज्ञायाः स्वरूपज्ञापनार्थम् अनुबन्धं करोति उद्देशः कः आचार्यस्य इति चेत् ये अकारादयः वर्णाः सन्ति ते एव उद्दिष्टाः द्वितीयः हेतुः कः इति चेत् एते अनुबन्धाः ये सन्ति ते अकारादिवर्णानां प्रत्यायनं प्रत्याहारेण भवति प्रत्याहारस्य प्रत्यायनं प्रत्याहारस्य ज्ञानं तावत् अनुबन्धेन भवति एवं च एतेषां नकारादीनां ककार नकारादीनां तत्र सूत्रे किमर्थम् उपयोगः कृतः इति चेत् अण् इति संज्ञा यथा स्यात् अण् इति स्वरूपस्य ग्रहणं यथा स्यात् अण् इति संज्ञायाः कृते स्वरूपग्रहणं यथा भवेत् इति कृत्वा तत्र नकारस्य प्रयोगः कृतः ये जो नकार का प्रयोग हमने सूत्रकार ने किया है तो सूत्रकार ने ककार का नकार का ये जो अनुबंध है उनका ग्रहण इसलिए किया है ताकि हमें अण् इस प्रत्याहार का स्वरूप पता लगे अण् ये जो प्रत्याहार है स्वरूप से ज्ञात जो प्रत्याहार है वह हमें अकारों का ग्रहण कराता है अकारादियों का ग्रहण कराता है तो ये साक्षात अकार जैसे ग्रहण करते हैं हम वैसे इस नकार का प्रयोजन नहीं है अनुबंधों का ग्रहण जो है इसलिए सूत्र में नहीं होता है अच प्रत्याहारों में नहीं होता है क्योंकि ये जो नकार है वो अकार के प्रत्यायन के योग्य जो अच प्रत्याहार है या अण् प्रत्याहार है या अक प्रत्याहार है उस प्रत्याहार का स्वरूप जो है उसको जतलाने के लिए सूत्र में अनुबंधों का स्थान है तो ये प्रधान क्या हुआ प्रधान तो अकारादि वर्ण हुए नकारादि जो है वो अप्रधान होते गए एकं निमिषम् अनादिभिः संज्ञाभिः वर्णान् प्रत्यायीषुः आचार्यते प्रत्याहारस्य यद्रूपप्रतिपादनाय अनुबन्धान् शास्ति प्रत्याहारस्य इदं स्वरूपम् अच् इति स्वरूपम् अक् इति स्वरूपम् अण् इति स्वरूपम् इति तस्य स्वरूपस्य ज्ञापनार्थं ककारं चकारं नकारं च इदं करोति एवं च नकारस्य इत्संज्ञा किमर्थमस्ति इति चेत् अच् इति प्रत्याहारस्य स्वरूपबोधनाय न तु अकारबोधनाय अतः एते अप्रधानभूताः सन्ति ततश्च परार्थम् उपादीयमानाः अप्रधानाः अनुबन्धाः तेषामपि नकारादीनां स्वरूपप्रत्यायनं हलादिषु भवत्येव इदानीम् एकः द्वितीयः आक्षेपः मध्ये समाविशति किमर्थं किमिति चेत् अयं नकारः द्विरूपः वर्तते इति कश्चित् वदति द्विरूपः इत्युक्ते अयं नकारः यथा प्रत्याहारबोधनार्थम् अच् इति प्रत्याहारस्य स्वरूपस्य ज्ञापनार्थं यथा नकारः चकारः एते अनुबन्धाः उच्यन्ते ते
परार्थमुपादीयमानाः स्वरूपमपि प्रत्याययन्ति इति कश्चित् वदेत्। प्रश्नः अवगतो वा? हाँ, ये जो नकार है, ये जो अनुबंध है, ये जैसे प्रत्याहार के निर्माण में अपना योगदान देते हैं, वैसे वो अपने स्वरूप का भी प्रत्यायन हो सकते हैं, प्रत्यायक हो सकते हैं ना। तो अपने स्वरूप को भी वो जतलाएंगे, साथ साथ वो जो अनुबंध प्रत्याहार का जो स्वरूप है उसको भी जतलाएंगे। वो अपना स्वरूप और प्रत्याहार निर्माण, उन दोनों में वो सहायक हो सकते हैं। तो दो दो कार्य एक साथ हो सकते हैं ना। तो इस कारण नकार ककार आदि उनका स्वरूपस्य तथा अत भिन्नः डिफरेन्स् न ज्ञातुं शक्नोमि। एवम् एक वदामि। इदानीम् अच् इति प्रत्याहारः वर्तते, पश्यामः। अच् इति प्रत्याहारः वर्तते। अत्र के वर्णाः सन्ति? अकारादारभ्य औकारपर्यन्तं वर्णाः सन्ति। अत्र ये स्वराः सन्ति तेषां किं प्रयोजनम् इति चेत् तेषां स्वरूपज्ञापनमेव प्रयोजनम्। अ इति वर्णस्य अ इति रूपेण ग्रहणं यथा स्यात्। परन्तु अयं चकारः वर्तते कुत्र? ए ओं ऐ औच् इत्यत्र चकारः वर्तते। अस्य चकारस्य किं प्रयोजनं? चकारस्य च इति रूपेण ग्रहणं भवतु इत्यर्थं वा, अथवा अच् इति प्रत्याहारः वर्तते, तत्र अन्तिमः इत्संज्ञकः वर्णः कः इति प्रश्ने कृते अयम् अहमेव अन्तिमः, अयमेव चकारः एव अन्तिमः इति अहमहमिकया तत्र चकारः प्रादुर्भूयात् इत्येवमर्थं तत्र चकारस्य निर्देशः कृतः इत्यपि वक्तुं शक्यते खलु। यथा अकारः स्वरूपं प्रत्याययति, एवमेव चकारः अपि स्वरूपं प्रत्याययेत् इति कृत्वा आक्षेपः कृतः। तथा उच्यते न अत्र चकारस्य ग्रहणं न भवति। कुतः इति चेत् अयं चकारः एतदर्थं न उपदिष्टः, स्वरूपप्रत्यायनं करोतु इत्यर्थं न उपदिष्टः। तर्हि किमर्थम् उपदिष्टः इति चेत् अच् इति प्रत्याहारः कश्चित् भवति, अकारः अनन्तरम् अच् इति प्रत्याहारः। अच् इति प्रत्याहारे तावत् अन्तिमः अनुबन्धकः कः, अनुबन्धवर्णः कः इति प्रश्ने कृते अयं चकारः भवतु, उपस्थितो भवतु इति कृत्वा तत्र चकारस्य निर्देशः कृतः। चकारः इदानीं कीदृश किमर्थम् उपदिष्टः इति चेत् स्वरूपप्रत्यायनार्थं न, अपि तु अच् इति प्रत्याहारे चकारेण अहम् अत्रस्थः एव चकारः गृह्णीयात् इत्येवमर्थं तत्र चकारस्य निर्देशः कृतः, न तु स्वरूपप्रत्यायनार्थम्। अहं चकारः अस्मि। इदानीम् उदाहरणं पश्यामः। कपै चटतौ इति सूत्रं वर्तते। वर्तते वा? ख फ छ ठ त चटतौ कपे ष स हल् इति सूत्राणि वर्तन्ते। तत्र चकारः ख फ छ ठ त चटतौ इति सूत्रं। तत्र चकारस्य किं स्थानं? तत्र किं प्रयोजनं? स्थानं मास्तु, किं प्रयोजनं? चकारस्य स्वरूपं स्वरूपज्ञानमेव प्रयोजनं। चकारस्य स्वरूपग्रहणं यथा स्यात्, चकारः चकाररूपेण गृह्णीयात् इति। एवमेव अत्रापि अस्ति वा इति प्रश्नः। ऐ औच् इत्यत्रापि चकारः वर्तते, तस्य तद्रूपमेव प्रयोजनमस्ति वा इति चेत् न। अत्र अन्यदपि प्रयोजनं। किं प्रयोजनं? स्वरूपप्रत्यायनं तु भवति, एवमेव तत्र अनुबन्धः, अनुबन्धेन अच् इति प्रत्याहारनिर्माणार्थम् अयं चकारः उपयुक्तः। एवं च स्वरूपप्रत्यायनम् अनुबन्धकरणम् इति उभयं प्रयोजनम् अस्य। तत्र अस्माभिः किं निरसनं कस्य क्रियते इति चेत् स्वरूपप्रत्यायनम् अनुबन्धानां नास्ति, केवलं प्रत्याहारनिर्माणौ एव, प्रत्याहारनिर्मितौ एव तस्य उपयोगः भवति इति अस्य अंशस्य समर्थनं क्रियते। तस्य स्वरूपप्रत्यायनं नास्ति,
अनुबन्धानां स्वरूपप्रत्यायनं नास्ति, केवलम् अनुबन्धनिर्मितौ तस्य उपयोगः भवति इति एतदंशस्य समर्थनं क्रियते। अत्र उच्यते प्राधान्यम् अप्राधान्यम् इति। येषां वर्णानां स्वरूपप्रत्यायनम् अस्ति, केवलं तस्य स्वरूपस्य ज्ञानं भवतु इति उच्यते, ते वर्णाः प्रधानभूताः वर्णाः। ये च वर्णाः अनुबन्धाय प्रत्याहारार्थम् उपयुक्ताः, णकारः, ककारः, चकारः इत्यादि, ते वर्णाः अनुबन्धार्थम् उपादीयमानाः स्वरूपप्रत्यायने असमर्थाः भवन्ति, एकत्र उपयुक्ताः इति कृत्वा। अब एक व्यक्ति का अगर दो दो काम है और एक व्यक्ति कोई एक ही काम करता है, तो हमें क्या करना चाहिए? सबको एक एक काम दे दो, ऐसे बता दिया किसी ने। एक व्यक्ति जो काम को जो कराता है, वो नायक जो है, सबको बता दिया कि हर एक व्यक्ति एक एक काम करे। तो एक व्यक्ति जो है वो एक किस्म का काम करने लग गया, अपना स्वरूप को दिखाने लग गया, अकार, इकार, उकार। अब जो ये चकार है, अब जो ये नकार है, वो जो नकार है, वो कहने लगे कि हम दो दो काम करेंगे। क्या कहा? एक अपना स्वरूप को भी दिखाएंगे, हम जो है प्रत्याहार के निर्माण में भी उपयुक्त हो जाएंगे। तो उन्होंने कहा कि आप स्वरूप को जतलाने के लिए यहाँ पर आपकी जरूरत नहीं है। क्यों? क्योंकि आपका स्वरूप जो है आगे जताएंगे, जैसे कपय चटतौ कपय, इन सारे सूत्रों में आपका स्वरूप जो है वहां पर प्रकाशित होने वाला है। आप यहाँ सिर्फ प्रत्याहार के निर्माण में उपयुक्त हो जाए। आपका जो स्वरूप है उसको आगे जो आने वाले सूत्र हैं, कपय चटतौ, खप छटता चटतो कपय शसर हल, ये जो सारे सूत्र हैं, तो वहां आपका जो स्वरूप है वो वैसे ही प्रकाशित होने वाला है। तो यहाँ आप केवल अनुबंध के निर्माण में उपयुक्त हो जाए। आपका स्वरूप यहाँ पर, आपका जो स्वरूप है न क, ये जो स्वरूप है आपका, इसका यहाँ पर हम उपयोग नहीं लेंगे। तो अच प्रत्याहार में जो नकार है वो स्वरूप प्रत्यायन के लिए नहीं है, वो तो केवल अनुबंध अच प्रत्याहार निर्माण के लिए है। तो ये अप्रधान हो गए। तो अप्रधान हो जाने के कारण प्रधान और अप्रधान के दोनों के विषय में केवल प्रधान ही गृहीत होता है, अप्रधान जो है ग्रहण नहीं होता, प्रधानों का ग्रहण नहीं होता है। अयि उन ऋलृक् तत्र अनुबन्धाः उपादीयमानाः अकारादीनां स्वरूपं प्रत्याय्य कृति भवन्ति। ये जो अनुबंध है ये अच प्रत्याहार निर्माण करवा के उस अच प्रत्याहार के द्वारा अकारादियों का ग्रहण कराने से इनका कृतार्थता बन जाती, ये कृतकृत्य हो जाते हैं नकार अनुबंध। तो ये दूसरों के स्वरूप को प्रत्यायन करने में वो अपना योगदान दे दिए। तो दूसरों के लिए जो रहते हैं वो परार्थ हो गए, जो परों के लिए होंगे वो गौण हो जाते हैं। जो परार्थम उपादीयमानाः प्रधानाः न भवन्ति, ते अप्रधानाः भवन्ति। जो दूसरों के लिए रहते हैं, जो दूसरों की सहायता के लिए रहते हैं, वो प्रधान नहीं होते हैं, वो अप्रधान हो जाते हैं। तो यहाँ अपना स्वरूप जो दिखाता है वो प्रधान, जो दूसरों को अपने स्वरूप दिखाने में मदद करता है वो अप्रधान। तो अप्रधान हो गए ये सारे अनुबंध। तो तत्र अनुबन्धाः उपादीयमानाः अकारादीनां स्वरूपं प्रत्याय कृति भवन्ति। तो परेषाम् उपयोगाय एते अनुबन्धाः सन्ति। परेषां स्वरूपं प्रत्यायनं कर्तुम् एते उपयुक्ताः इति कृत्वा तेषां प्रयोजनं समाप्तम्। इदानीं तेषाम् उपयोगः नास्ति, तेषां स्वरूपप्रत्यायनम् अपि न भवति तत्र। अतः प्रधानम् अप्रधानम् इति यत्र भवति तत्र प्रधाने एव कार्यसम्प्रत्ययः भवति। अच्चिति संज्ञा कस्य भवति इदानीम् इति चेत् प्रधानभूताः वर्णाः ये सन्ति अकारादयः, तेषामेव अच्चिति संज्ञा भवति। नकारादीनाम् अनुबन्धानां तावत् ग्रहणं नास्ति, अच् प्रत्याहारे ग्रहणं नास्ति, तेषाम् अप्रधानत्वात्। अवगतं वा? प्रधान उच्यताम्।
प्रधान अप्रधानयोः प्रधाने कार्यसम्प्रत्ययः इति न्यायः। तस्य न्यायस्य अनुसारेण प्रधानानामेव अकारादीनां ग्रहः भवति, न तु अप्रधानानाम् अनुबन्धानाम् इति। अवगतं वा? अवगतम्। इदानीं तृतीयं कारणं पश्यामः। आचारात् अप्रधानत्वात् तृतीयं कारणं लोपश्च बलवत्तरः इति। लोपश्च बलवत्तरः। इदानीम् एतत् सर्वैः अवगन्तुं शक्यते। अनुबन्धः इत्संज्ञा केन भवति? एतेषां वर्णानाम् अयवुण् इत्यत्र नकारस्य ऋलृक् इति ककारस्य केन सूत्रेण भवति? हलन्त्यं। हलन्त्यम् इति सूत्रस्य अनन्तरं तस्य किं भवति? तस्य लोपः। तस्य लोपः इति इत्संज्ञकस्य लोपः भवति। इदानीम् अच् प्रत्याहारः कथं भवति? आदिः अन्त्येन इता सह, आदिरन्त्येन सहेता इति सूत्रेण। आदिरन्त्येन सहेता इति सूत्रस्य सञ्चारस्य पूर्वमेव किं भवति? तस्य लोपः इति लोपः भवति। तस्य लोपः इति लोपः भवतु वा, आदिरन्त्येन सहेता इति ग्रहणं भवतु वा इति प्रश्नः भवति। आदिरन्त्येन सहेता इति सूत्रस्य सञ्चारः आदौ भवति वा, अथवा तस्य लोपः इति लोपस्य सञ्चारो भवति वा? उत्तरम् उच्यते लोपश्च बलवत्तरः। बलवान् लोपः, लोपस्य बलवत्वात् आदौ लोपः भवति। लुप्तानां वर्णानां संज्ञा न शक्यते कर्तुम्। यदि वर्णाः लुप्ताः जाताः न सन्ति एव, अप्रयुक्ताः वर्णाः, तर्हि अप्रयुक्तानां कथं संज्ञा कर्तुं शक्यते? यः जातः भवति तस्य नामकरणं कर्तुं शक्यते। यः न जायते एव अथवा यः नास्ति एव तस्य नामकरणं कथं शक्यते कर्तुम्? इदानीं लोपः इत्युक्ते कः अर्थः लोपस्य? प्रसक्तस्य अदर्शनं लोपः। प्रसक्तः परन्तु तस्य प्रयोगः नास्ति, तस्य अदर्शनम् इत्युक्तम्। तस्य लोपः इति संज्ञा उक्ता। प्रसक्तस्य अदर्शनं लोपः इति। इदानीम् इत्संज्ञा यस्य वर्तते सः लुप्यते। नाम इत्संज्ञायाः इत्संज्ञकस्य वर्णस्य प्रयोगात् पूर्वमेव तस्य अदर्शनं भवति। प्रयोगः एव नास्ति इति चेत् तर्हि अयवुण्यत्र नकारः नास्ति इत्येव खलु अर्थः। अयवुण्यत्र नकारः प्रसक्तः परन्तु न दृश्यते, स लुप्तः। तस्य लुप्तत्वात् अच् इति संज्ञा विद्यमानानां भवति, अविद्यमानानां कथं स्यात्? अविद्यमानानां ककार नकार नकारादीनां कथं स्यात्? अतः लोपश्च बलवत्तरः इति कृत्वा लोपेन लुप्तत्वात् तेषां ग्रहणं नास्ति इति क्रमशः वर्णयति। इदानीं बलवत्तरः इति पदं, लोपश्च बलवत्तरः, अयं तरप् प्रत्ययः कस्मिन् अर्थे भवति? तरप्, पटुतरः, यदा तुलना क्रियते, द्वयोः तुलना यत्र क्रियते तदा तरप् प्रत्ययस्य प्रयोगः भवति। एतत्तु सर्वैः ज्ञातमेव। अयमपि बलः अथवा अयमपि बलवान्, अयमपि बलवान्, अनयोः मध्ये अयं पुरुषः बलवत्तरः। अयमपि पटुः, रामः अपि पटुः, कृष्णः अपि पटुः। रामकृष्णयोः मध्ये कृष्णः अधिकः पटुः इति कृत्वा पटुतरः कृष्णः इति वक्तुं शक्यते। यत्र द्वयोः मध्ये तुलना तौल्यं यत्र क्रियते, द्विवचन विभज्योपपदे तरवीयसनो इति सूत्रम्। इदानीं बलवत्तरः इति उच्यते, तर्हि अयमपि बलवान्, अयमपि बलवान्, अनयोर्मध्ये अयम् अतिशयेन बलवान् इति कृत्वा बलवत्तरः इति वक्तव्यम्।
परन्तु अत्र तरप्रत्ययः स्वार्थे भवति, अयं विशिष्टः। बलवान् इत्यस्मिन्नेव अर्थे बलवत्तरः इति प्रयोगः। कंपैरिसन् किमपि नास्ति, अत्र तौल्यं किमपि नास्ति। अत्र बलवान् इत्यस्मिन्नेव अर्थे तरप्रत्ययस्य भवति प्रयोगः। एवं कर्तुं शक्यते वा? द्विवचन विभज्योपपदे तरबीयसनौ इति सूत्रं कृत्वा भवन्तः तत् तौल्यं, यत्र तौल्यं नास्ति एव विषयः, तौल्यविषयः नास्ति एव, तत्रापि भवद्भिः तरप्रत्ययस्य प्रयोगः क्रियते वा इति यदि सूत्रकारं पृच्छन्ति तर्हि सूत्रकारः एकं सूत्रं निर्दर्शयति। किमिति? अल्पाच्तरम् इति सूत्रमस्ति एकम्। अल्पाच्तरम्, अल्पाच्तरम् इति सूत्रं दृष्टं वा, श्रुतं वा पूर्वं? एक्साक्ट्, द्वन्द्वसमासविषये इदं सूत्रम् उक्तं। द्वन्द्वसमासविषये यत्र पदानां समासः क्रियते, द्वन्द्वसमासः क्रियते, तत्र कस्य शब्दस्य आदिमः प्रयोगः कर्तव्यः, कस्य च अन्तिमः तदनन्तरम् इति शङ्कायाम् उच्यते। अल्पाच्तरम्, यत्पदम् अल्पाच् भवति, यत्पदम् अल्पाच् भवति, यस्मिन् पदे अत्संज्ञकाः वर्णाः अल्पीयांसः भवन्ति, तर्हि ते शब्दाः अल्पाच्। अल्पाच्तरम्, अल्पाच् एव अल्पाच्तरम्। अयमपि अल्पाच्, अयमपि अल्पाच्, अयम् अतिशयेन अल्पाच् इति वक्तुं न शक्यते। ये अल्पाः सन्ति तर्हि अल्पाच्। अल्पाच् इति शब्दे अल्पाच्तर शब्दप्रयोगं करोति। अल्पाच् इति प्रयोक्तव्ये अल्पाच्तरम् इति करोति सूत्रकारः। अत्रापि तरप्रत्ययः स्वार्थे कृतः। एवमेव अल्पाच्तरम् इति सूत्रकारस्य निर्देशं महोदय क्षम्यतां महोदय, अल्पाच् नाम किं न श्रुतम्। अल्प अच्, अल्प अल्प इत्युक्ते न्यूनाः, न्यूनाः अत्संज्ञकाः ह्रस्वः, येषां वर्णः अल ह्रस्वः न, अल्पाः इत्युक्ते न्यूनाः। उदाहरणार्थं न्यूनाः लेस् नम्बर्, येषां संख्या न्यूना अस्ति, ते अल्पा। उदाहरणं वदामि। इदानीं वासुदेवः इति पदमस्ति, वासुदेवः इति पदमस्ति। अत्र कति अत्संज्ञकाः वर्णाः सन्ति? चत्वारः। वासुदेवः, वा इत्यत्र वा आकारः, सु इत्यत्र उकारः, दे इत्यत्र एकारः, वः इत्यत्र अकारः। एवं कृत्वा चत्वारः अत्संज्ञकाः वर्णाः सन्ति। इदानीं रामः इति अन्यत् पदं वर्तते, रामः इति पदं वर्तते। अत्र कति अत्संज्ञकाः वर्णाः सन्ति? द्वा एव स्तः, द्वा एव स्तः। द्वौ अत्संज्ञकौ, रा इत्यत्र आकारः, म इत्यत्र अकारः। इदानीं वासुदेवश्च रामश्च इति द्वन्द्वसमासः कृतः। द्वन्द्वसमासः कृतः। द्वन्द्वसमासे कृते रामवासुदेवौ इति वक्तव्यं वा, वासुदेवरामौ इति वक्तव्यं वा इति प्रश्नः आयाति। तत्र उच्यते अल्पाच्तरम्, रामवासुदेवौ इत्येव वक्तव्यं। कुतः? अल्पाच्तरम्, अल्पाच् शब्दः पूर्वं प्रयुज्यते। अल्पाच् शब्दः पूर्वं प्रयुज्यते। इदानीम् अल्पाच्तरम् इत्युक्तम्। अल्पाच्तरम् इति वक्तव्ये किं भवेत्? उभयमपि अल्पाच् भवेत्, द्वौ अपि पदौ अल्पाच् भवेत्, भवेतां सारी भवेतां। यदा रामः इति पदमपि अल्पाच्, वासुदेवः इति पदमपि अल्पाच्, तदा अनयोर्मध्ये रामः अल्पाच्तरः इति वक्तुं शक्यते। परन्तु वासुदेवः इति अल्पाच् नास्ति एव, रामः इति पदमेव अल्पाच्। तर्हि अल्पाच्तरम् इति वक्तुं शक्यते वा? न शक्यते। तथापि सूत्रकारः किं करोति? अल्पाच्तरम् इति वदति। अत्र तरशब्दस्य को अर्थः इति चेत् स्वार्थ एव। अल्पाच्
इति अल्पाच् तरम्। अल्पाच् इत्यस्मिन्नेव अर्थे अल्पाच् तर शब्दस्य प्रयोगं करोति। ये जो लास्ट पॉइंट, ये लास्ट पॉइंट में समझ में राम और वासुदेव में अल्पाच राम में है, तो अल्पाच धर्म स्वार्थे मतलब इसका क्या मतलब? अब देखिए, अल्पाच तर ये शब्द को अगर प्रयोग करते हैं, अल्पाच तर, हाँ, अल्पाच तर शब्द का प्रयोग से पहले हमें एक वाक्य करना होगा। वो क्या होगा वाक्य? राम हाँ, भी अल्पाच है, वासुदेव हाँ, भी अल्पाच है, इन दोनों के बीच में राम जो है अल्पाच तर है, ये कहना होगा। हाँ, हाँ। क्या ऐसी स्थिति है यहाँ पर? वासुदेव भी अल्पाच है क्या? नहीं, उसमें वो नहीं तो है। है ही नहीं है। हाँ। राम शब्द ही अल्पाच है। तो यहाँ एक अल्पाच है, एक बहुवच है, यही दो अवस्था है यहाँ पर। एक अल्पाच है, एक बहुवच है, बहुवच वाला है बहुवच। एक बहुवच शब्द है, एक द्विच शब्द यानी अथवा अल्पाच शब्द है। तो इन दो अवस्थाओं में आप ये तुलना नहीं कर सकते हैं कि राम भी अल्पाच, वासुदेव भी अल्पाच, इन दोनों अल्पाचों के बीच में राम जो है अल्पाच तर है, अधिक अल्पाच है, ये नहीं कह सकते हम। तो अल्पाच तरम, ये जो सूत्रकार का जो रचना है, इसमें तर शब्द का प्रयोग, जो तर ये जो प्रत्यय का प्रयोग किया है, ये ठीक नहीं बैठता है। तो तुलना ये जो अर्थ है, इसमें सूत्रकार ने वो अल्पाच तरम शब्द का सूत्र में तर ये जो प्रत्यय का प्रयोग इसलिए किया है, ये तुलना नहीं कर रहा है तर प्रत्यय, ये तो स्वार्थ को बताने के लिए। अल्पाच इतना ही अर्थ है अल्पाच तर शब्द का भी। जो अल्पाच है वो पूर्व प्रयोग होता है, जो अल्पाच शब्द हैं वो पूर्व प्रयोग होते हैं, जो अल्पाच नहीं है वो अनंतर प्रयुक्त होंगे द्वंद्व समास में। तो यही सूत्रार्थ है। जो अल्पाच तर है ये कहेंगे, तो अल्पाच तर ये तुलना हम कर नहीं सकते राम और वासुदेव में। तो इस कारण वहां जो तरप प्रत्यय है वो तुलना इस अर्थ में नहीं हुआ है, जो स्वार्थ को बताने के लिए है। तो इसका मतलब ये निकला कि तर प्रत्यय जो है हमेशा तुलना इस अर्थ में होता है, ऐसा नहीं है। कभी कभार आपको स्वार्थ को बताने के लिए, बिना कुछ अर्थ को बताने के लिए, प्रकृति का जो अर्थ है वही अर्थ तर प्रत्यांत शब्द का भी होगा। तो इसमें भी हमें तरप शब्द का प्रयोग किया, तरप प्रत्यय का दर्शन किया हमने अल्पाच तरम सूत्र। तो उसको दिमाग मस्तिष्क में रखते हुए बलवत तरह शब्द का प्रयोग किया है। तो बलवत तरह का मतलब क्या है? ये भी बलवान वो भी बलवान, इन दोनों के बीच में ये बलवत्तर, ऐसा तुलना नहीं है। यहाँ बलवान इतना ही अर्थ को बताने के लिए बलवत तरह शब्द का प्रयोग किया है। तो ये स्वार्थ में तरप प्रत्यय। तो बलवान एव बलवत्तरः, अत्र अयमपि बलवान अयमपि बलवान, अनयोर्मध्ये एषः अतिशयितः बलवान अथवा अधिकः बलवान इति बलवत्तरः, ये अर्थ नहीं है। अयम् अर्थः अत्र अभिप्रेतः नास्ति। प्रयोगे एतादृशः अस्ति वा? स्वार्थे प्रत्ययस्य प्रयोगः तरप्रत्ययः द्रष्टव्यम्। अस्माभिः प्रयोगाः न दृष्टाः, दर्शनीयाः ते प्रयोगाः। अल्पाच तरम इत्यत्र यथा अस्माभिः दृष्टम् इदानीं, to suit our essentials एतादृशः इंटरप्रिटेशन् इति न भवति वा? तथा न, आधिक्येन तावत् तौल्यं दर्शयति एव। आधिक्येन क्वचित् तौल्यमेव दर्शयति तरप्रत्ययः। तौल्यं भवति तत्र एवं कंपैरिजन बिटवीन टू यदस्ति तत्तु अस्ति एव प्राधान्येन। क्वचित् प्रयोगाः एवं सन्ति, महाकवीनां प्रयोगाः, महर्षिणां प्रयोगाः क्वचित् एवं सन्ति यत्र तौल्यं न दृश्यते, तथापि तरप्रत्ययस्य दर्शनं भवति। क्वचित् आधिक्येन नास्ति, सर्वत्र भवति एवम् इति न। एतद् दृष्ट्वा अस्माभिरपि स्वार्थे तरप्रत्ययस्य प्रयोगः करणीयः इति न। यदि वयम् एकं श्लोकं रचयामः, तत्र तरप्रत्ययान्तं स्वार्थे प्रयुक्त्वा तत्र प्रयुज्य तत्र अत्र स्वार्थे तरप्रत्ययः यथा अल्पाच् तरम् इति सूत्रे सूत्रकारस्य निर्देशः वर्तते, एवमेव अत्रापि मया विरचिते श्लोके अपि अत्र तरप्रत्ययः स्वार्थे भवति इति वक्तुं न शक्यते। तथा प्रयोगः नैव करणीयः। एतेषां प्रयोगानां साधुत्व अन्वाख्यानार्थम् एतत् सर्वम्।
ऋषीणाम् अयं श्लोकः कः अयं श्लोकः वर्तते प्रत्याहारेऽनुबन्धानां कथमज्ग्रहणेषु न आचारादप्रधानत्वात् लोपश्च बलवत्तरः इति भाष्यकारस्य श्लोकः नास्ति। अयं श्लोकस्तावत् भाष्यकारस्य भाष्ये उक्तं वर्तते इदम् अयं श्लोकस्तावत् भाष्ये पठितः। भाष्यकारस्य यः श्लोकः प्रत्याहारविषये उक्तः सः वृत्तिकारं तं श्लोकम् अत्र वृत्तिकारः अनुवर्तयति, तस्य व्याख्यानं वयं स्वग्रन्थे करोति एषः। अतः बलवत्तरः इति वृत्तिकारस्य पदं नास्ति, बलवत्तरः इति पदं वृत्तिकारस्य प्रयोगः नास्ति, बलवत्तरः इति भाष्यकारस्य प्रयोगः। ऋषिप्रयुक्तत्वात् तस्य साधुत्वं यथा कथञ्चित् अन्वाख्येयम् अस्माभिः। अवगतं वा? इदानीं बलवान् एव बलवत्तरः, क्षम्यताम्, बलवान् एव बलवत्तरः स्वार्थेतरप्रत्ययः यथा अल्पाच्तरम्, अल्पाच्तरम् इति सूत्रे यथा अल्पाच्तरम् इति शब्दस्य प्रयोगः दृष्टः, एवमेव अत्रापि तरप्रत्ययस्य दर्शनं करणीयम्। प्रत्याहारेषु मध्यपतितानाम् अनुबन्धानाम् अजादिग्रहणम् अजादिषु ग्रहणं तेषां तस्य लोपः इति लोपेन लुप्तत्वात् न भवति। इदानीं शङ्का आयाति, इदानीं लोपः करणीयः वा इत्संज्ञां कृत्वा ग्रहणकशास्त्रेण ग्रहणं करणीयं वा इति। इदानीम् इत्संज्ञा कृता, अयुण् इति नकारस्य इत्संज्ञा कृता, इत्संज्ञां कृत्वा इदानीम् आदिरन्त्येन सहेता इति सूत्रस्य सञ्चारं करणीयं वा इति सूत्रं सञ्चरणीयं वा, अथवा तस्य लोपः इति सूत्रस्य इति सूत्रेण लोपः करणीयो वा इति प्रश्नः आयाति। आपको पहला क्या करना चाहिए कि आपने इत्संज्ञा तो कर दी, हलन्त्यम इस सूत्र से आपको इत्संज्ञा मिल गई नकार को। नकार के इत्संज्ञा होते ही या आप आदिरन्त्येन सहेता इस सूत्र को आप संचारित कर सकते हैं, या तो तस्य लोपः इस सूत्र का संचार कर सकते हैं। क्या करना चाहिए? आप आदिरन्त्येन सहिता सूत्र को अगर संचारित करेंगे तो अनुबंधों का जो नकार ककार आदि हैं उन सबको अच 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 ये संज्ञा मिल जाती है। या अगर आप तस्य लोपः सूत्र का संचरण करेंगे तो वहां लुप्त होने के कारण इनका नकार ककार आदि अनुबंधों का अच ये संज्ञा, क्योंकि वो है ही नहीं तो इनकी संज्ञा नहीं होगी। तो ये अवस्थिति है। इदानीं हलन्त्यम् इति सूत्रस्य अनन्तरं किम् आदिरन्त्येन सहिता इति सूत्रस्य सञ्चारो वा तस्य लोपः इति सूत्रस्य सञ्चारः वा इति प्रश्ने किं करणीयं? विप्रतिषेधे परं कार्यम्। इदानीं विप्रतिषेधः जातः, तत्र परं सूत्रं किमस्ति? आदिरन्त्येन सहिता इति सूत्रं कुत्र पठितम्? प्रथमाध्यायस्य प्रथमे पादे पठितम् इदं सूत्रम्, आदिरन्त्येन सहेता इति। तस्य लोपः इति सूत्रं कुत्र पठितम्? प्रथमाध्यायस्य तृतीये पादे पठितम्। इदानीम् आदिरन्त्येन सहेता इति सूत्रापेक्षया तस्य लोपः इति सूत्रम् अनन्तरं वर्तते वा पूर्वं वर्तते वा? अनन्तरं वर्तते। अनन्तरं वर्तते। अतः विप्रतिषेधे सति परं यदस्ति तत् करणीयम् इति कृत्वा लोपः आदौ सञ्चरितो भवति। लोपे कृते इदानीं तस्य नाम प्रयोगाभावात् नकारादीनां तत्र दर्शनाभावात् इदानीं तेषां नकार ककार नकारादीनाम् अच् इति संज्ञा तेषां न भवति। अवगतं वा? लोपः एव करणीयः, आदिरन्त्येन सहेता इति न करणीयः आदौ इति शङ्कायाम् उक्तं। परत्वात् लोपः भवति। किम् आदिरन्त्येन सहेता इति सूत्रस्य सञ्चारो भवति वा अथवा तस्य लोपः इति सूत्रस्य सञ्चारः भवति वा इति शङ्कायाम् आदौ लोपः एव भवति। कुतः? विप्रतिषेधे परं कार्यम्। अवगतं वा? अन्यः अपि हेतुः उच्यते तत्र नित्यत्वाच्च, परत्वात् नित्यत्वाच्च लोपस्य बलवत्वम्। नित्यत्वं कथम् इति चेत् कृताकृतिप्रसङ्गित्वात् लोपस्य नित्यता।
कृताकृतप्रसङ्गित्वम् इति उच्यते। कृतञ्च अकृतञ्च कृताकृतं दृष्टं वा इदं? कृतञ्च अकृतञ्च इति तेननै विशिष्टेनानै इति सूत्रम्। तेननै विशिष्टेनानै इति सूत्रं वर्तते। तत्र समासः उच्यते कृतञ्च अकृतञ्च इति कृताकृतं। कर्मधारी समासविषये कृताकृतम् इति। इदानीं पश्यन्तु, अयवुण् इति सूत्रं वर्तते, ऋलृक् इति सूत्रम्। अच् इति प्रत्याहारः क्रियते। अच् इति प्रत्याहारे तावत् एतेषाम् अनुबन्धानां नकार ककार ङकारादीनां इत्संज्ञां हलन्त्यम् इति सूत्रेण कुर्मः। तदनन्तरम् आदिरन्त्येन सहेता इति सूत्रस्य सञ्चारं कुर्मः। तेन किं भवति? नकारादीनां नकार ककार ङकारादीनामपि अच् इति संज्ञा भवति। भवति वा? तदनन्तरमपि तस्य हलन्त्यम् इति सूत्रेण इत्संज्ञा अस्ति इति कारणेन तस्य लोपः पुनः प्रवर्तते। लोपः तावत् इत्संज्ञानन्तरम् आदिरन्त्येन सहेता इति सूत्रस्य सञ्चारात् पूर्वमपि प्रवृत्ता आसीत्, आदिरन्त्येन सहेता इति सूत्रस्य सञ्चारस्य अनन्तरमपि प्रवर्तते लोपः। अयं लोपः कृते अपि भवति अकृते अपि भवति। अवगतं वा? आदिरन्त्येन सहेता इति सूत्रस्य सञ्चारे कृते अपि तस्य लोपः इति सूत्रस्य सञ्चारः भवति वा न वा? अयवुण् इति सूत्रं, ऋलृक् एवोङ् ऐ औच् इति सूत्राणि सन्ति। तत्र अच् इति प्रत्याहारे अयवुण् इति नकारस्य, ऋलृक् इति ककारस्य, एवोङ् इति नकारस्य च इदानीम् इत्संज्ञा कृता हलन्त्यम् इति सूत्रेण। तस्य अनन्तरं हलन्त्यम् इति सूत्रेण यदा इत्संज्ञा क्रियते तस्य अनन्तरम् इदानीम् आदिरन्त्येन सहिता इति सूत्रं सञ्चारयामः। तदा किं भवति? एतेषां नकार ककारादीनामपि व्यञ्जनानामपि अच् इति संज्ञा भवति। अच् इति संज्ञा यदा भवति तस्य अनन्तरमपि लोपस्य प्रवृत्तिर्भवति वा न वा? भवति। कुतः? तस्य बाधकं किमपि नास्ति। इत्संज्ञा एतेषां नकारादीनाम् इत्संज्ञा अस्ति इति कारणेन अच्संज्ञा भवतु, तस्य उपरि अपि अस्य लोपस्य प्रवृत्तिर्भवत्येव। आदिरन्त्येन सहेता इति न कुर्मः। हलन्त्यम् इति सूत्रेण इत्संज्ञां कृत्वा आदिरन्त्येन सहेता इति अकृत्वा पश्यामः किं लोपः प्रवर्तते वा न वा इति चेत् तदापि प्रवर्तते लोपः। एवं च आदिरन्त्येन सहेता इति सूत्रं कुर्वन्तु न वा कुर्वन्तु लोपस्य प्रवृत्तिर्भवत्येव। कृते अपि प्रवर्तते लोपः, अकृते अपि प्रवर्तते लोपः। एवं च नित्यः कः? लोपः नित्यः। इदानीम् इत्संज्ञां कृत्वा हलन्त्यम् इति सूत्रेण इत्संज्ञां कृत्वा ग्रहणकशास्त्रमिदस्ति अथवा प्रत्याहारनिर्माणशास्त्रमिदस्ति आदिरन्त्येन सहित। एतत् पश्यन्तु, यदा इत्संज्ञा भवति हलन्त्यम् इति सूत्रेण, तस्य अनन्तरं लोपं कुर्मश्चेत् तत्र नकारः ककारः ङकारादयः वर्णाः एते न सन्ति इति कारणेन आदिरन्त्येन सहित इति सूत्रं तत्र प्रवर्तते वा न वा? नैव प्रवर्तते। नकारस्य अच्संज्ञां करोति वा? अयवुण् इति सूत्रे नकारस्य इत्संज्ञानन्तरं लोपश्चेत् क्रियते, आदौ लोपः प्रवर्तते चेत् इदानीम् अणुदित्सवर्णस्य आदिरन्त्येन सहित इति सूत्रेण नकारस्यापि अच् इति संज्ञा वक्तुं शक्यते वा? न शक्यते। कुतः? लोपेन अपहृतत्वात्। लोपः जातः इति कृत्वा तत्र नकारस्य अभावात् इत्संज्ञायां सत्यामपि लोपे कृते अस्य नकारस्य अच् इति संज्ञा नास्ति। लोपे अकृते यदा लोपं न कुर्मः तदा तु भवति। यदा लोपः नास्ति, पूर्वं लोपः न सञ्चारितः, केवलम् अयवुण् इति सूत्रे नकारस्य हलन्त्यम् इति सूत्रेण इत्संज्ञा केवलं कृता, तदनन्तरं लोपस्य प्रवृत्तेः पूर्वं यदि
आदिरन्तेन सूत्रम् आदिरन्तेन इति सूत्रं सञ्चारयामस्तर्हि नकारस्य अत्संज्ञा भवति। लोपे कृते न भवति, लोपे अकृते तु भवति। अकृते भवति, कृते एवं च कृताकृतप्रसङ्गित्वात् कृतम् अकृतं कृतेऽपि प्रवर्तते अकृतेऽपि प्रवर्तते इति यत् शास्त्रं वर्तते तत् शास्त्रं नित्यं। यत् तथा नास्ति तत् अनित्यं। यत् शास्त्रं नित्यमस्ति तस्यैव आदौ तावत् तस्य सञ्चारः करणीयः। यच्च शास्त्रम् अनित्यं वर्तते तस्य न इति बाधबीजप्रकरणम् इति वर्तते। परिभाषेन्दुशेखरः इति वर्तते ग्रन्थः। श्रुतं स्यात् भवद्भिः। ग्रन्थः श्रुतः स्यात्। तत्र बाधबीजप्रकरणम् इति एकं प्रकरणं। तत्र परनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इति परिभाषानिरूपणविषये यत् परं वर्तते विप्रतिषेधे परं कार्यम्। एकं शास्त्रम् अन्यं शास्त्रं बाधते तत्र किं कारणम्? परम् अस्ति अतः बाधते। इदं शास्त्रं परम् अस्ति अतः बाधते इति विप्रतिषेधे परं कार्यं सूत्रं तु श्रुतम्। एवमेव अन्यान्यपि कारणानि उक्तानि शास्त्रे। तत्र अपरं कारणं नित्यत्वं। यत् शास्त्रं नित्यं प्रवर्तते तत् बलवत् भवति। तत् शास्त्रं बलवत् शास्त्रं भवति। दुर्बलं शास्त्रं बाधते। अत्रापि आदिरन्त्येन सहेता इति सूत्रस्य सञ्चारस्य विषये यदि वयं पश्यामः तर्हि नकारादीनाम् अनुबन्धानाम् अच्चिति संज्ञा सम्पादनार्थम् आदिरन्त्येन सहेता इति सूत्रं प्रवृत्तं। तं बाधित्वा नित्यत्वात् लोपः प्रवर्तते। लोपे प्रवृत्ते तत्र अणादीनां तत्र अविद्यमानत्वात् नकारादीनाम् अविद्यमानत्वात् अच् प्रत्याहारे अनुबन्धानां ग्रहणं न भवति। अनुबन्धानां ग्रहणम् एतदर्थं न भवति। आचारात् सूत्रकारस्य प्रवृत्तिः एवमस्ति इति कारणेन व्यवहारकारणं। द्वितीयं कारणम् अप्रधानत्वात्। परार्थम् उपादीयमानाः अप्रधानाः भवन्ति इति कारणेन अप्रधानत्वात्। तृतीयं कारणं तावत् लोपश्च बलवत्तरः। तस्य लोपेन अपहृतत्वात् अस्य किं न भवति? ग्रहणं न भवति। प्रत्याहारेषु अनुबन्धानां कुतो ग्रहणं न इति चेत् आचारात् अप्रधानत्वात् लोपश्च बलवत्तरः। अवगतं वा? अवगतं वा? आं महोदय, अवगतम्। एवं च तत्र तावत् कौमुदी मध्ये तावत् प्रत्याहारेषु तान्न ग्रहणम् अनुनासिकः इत्यादि निर्देशात् इत्येकमेव उक्तं कारणम्। अत्र अपरं कारणद्वयं नोक्तं तत्र कौमुदी मध्ये। अत्र तावत् तथा न। काशिकायाः पठनस्य प्रयोजनम् एतदपि अस्ति। भाष्यकारोक्तम् एतत् कारणत्रयं वर्तते। तेषां त्रयाणामपि कारणानां सङ्ग्रहणं करोति एषः वृत्तिकारः। भवन्तः यदि केवलं कौमुदीं पठन्ति तर्हि तत्र एकमेव वाक्यं प्रत्याहारेष्वितान्न ग्रहणम् अनुनासिकः इत्यादि निर्देशात् इति आचारस्य प्रवृत्तिमेव ज्ञापयति। तत्र आचारात् इति एकं कारणम् उक्तं तत्र। अपरं यत् कारणद्वयं वर्तते अप्रधानत्वम् अन्यत् लोपः इति, तत्तु नोक्तं तत्र। एतत् अस्य अध्ययनस्य एकं प्रयोजनं, काशिकाध्ययनस्य प्रयोजनं। भवतु वा? अत्र समापयामः। समयः अधिकः नीतः मया। भवता स्लाइड मध्ये जो नोट्स दत्तम् अस्ति, फ्रॉम विच कमेंट्री? फ्रॉम विच कमेंट्री? न्यासः पदमञ्जरी। ओके ओके। ग्रन्थमध्ये न्यासः इति एका व्याख्या वर्तते। पदमञ्जरी इत्यपि तत्र व्याख्या वर्तते। तदुभयं दृष्ट्वा तस्य संग्रहणं कृतं मया। आधिक्येन तत्र न्यासस्य अर्थः वर्तते। ओके। The Nyasa commentary you can refer to. Okay. It is more easy.
It is more easy and it is more helpful. Okay, thank you. भाषा भवतु भवतु अत्र समापयामः अग्रिमवारे बुधवासरे कुर्मः अस्तु धन्यवादः महोदय। धन्यवादः प्रश्नाः प्रष्टव्याः सन्ति वा धन्यवादः महोदय। धन्यवादः